ॐ नमो भगवते वासुदेवाय। अथ द्वितीयोऽध्यायः। नारद उवाच। वृथा खेदयसे बाले अहो चिन्तातुरा कथम्। श्रीकृष्णचरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकस्मलात्। पालिता गोपसुन्दर्यः स कृष्णः क्वापि नो गतः। त्वं तु भक्तिप्रिया तस्य सततं प्राणतोऽधिका। त्वया हूतस्तु भगवान् याति नीच गृहेष्वपि। सत्यादि त्रियुगे बोध वैराग्यौ मुक्तिसाधकौ। कलौ तु केवला भक्तिर्ब्रह्म सायुज्यकारिणी। इति निश्चित्य चिद्रूपः सद्रूपां त्वां ससर्जः। परमानन्द चिन्मूर्ति सुन्दरीं कृष्णवल्लभां। बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा। त्वां तदा ज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो भूद्धरिस्तदा। मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च। भूमौ भक्तविपोषाय छायारूपं त्वया कृतं। मुक्तिं ज्ञानं विरक्तिं च सह कृत्वा गता भुवि। कृतादिद्वापरस्यान्तं महानन्देन संस्थिता। कलौ मुक्तिक्षयं प्राप्ता पाखण्डामय पीडिता। त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च। पुत्रीकृत त्वयेमौ च पार्श्वे स्वस्यैव रक्षितौ। उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव। तथापि चिन्तां मुञ्चत्वामुपायं चिन्तयाम्यहम्। कलिना सदृशः कोऽपि युगो नास्ति वरानने। तस्मिंस्त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मास्तिरस्कृत्य पुरस्कृत्य महोत्सवान्। तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाविह। पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरम्। येषां चित्ते वसेद्भक्तिः सर्वदा प्रेमरूपिणी। न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वा सुरोऽपि वा। भक्तियुक्तमनस्कानां स्पर्शने न प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा। हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिका। नृणां जन्म सहस्रेण भक्तौ प्रीतिर्हि जायते। कलौ भक्तिः कलौ भक्तिर्भक्त्या कृष्णः पुरः स्थितः। भक्तिद्रोहकरा ये च ते सीदन्ति जगत्त्रये। दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः। अलं व्रतैरलं तीर्थैरलं योगैरलं मखैः। अलं ज्ञानकथालापैर्भक्तिरेकैव मुक्तिदा। सूतुवाच। इति नारद निर्णीतं स्वमाहात्म्यं निशम्य सा। सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। भक्तिरुवाच। अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला। न कदाचिद् विमुञ्चामि चित्ते स्थास्यामि सर्वदा। कृपालुना त्वया साधो मद्बाधा ध्वंसिता क्षणात्। पुत्रयोश्चेतना नास्ति ततो बोधय बोधय। सूतुवाच। तस्या वचः समाकर्ण्य कारुण्यं नारदो गतः। तयोर्बोधनमारेभे कराग्रेण विमर्दयन्। मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन्। ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्य प्रमुध्यताम्। वेद वेदान्त घोषैश्च गीता पाठैर्मुहुर्मुहुः। बोध्यमानौ तदा तेन कथञ्चिच्चोत्थितौ बलात्। नेत्रैरन्वलोकन्तौ जृम्भन्तौ शालशाउभौ। बकवत्पलितौ प्रायः शुष्ककाष्ठसमाङ्गकौ। क्षुच्छामौ निरीक्ष्यैव पुनः स्वापपरायणौ। ऋषिश्चिन्तापरो जातः किं विधेयं मयेति च। अहो निद्रां कथं याति वृद्धत्वं च महत्तरम्। चिन्तयन्निति गोविन्दं स्मारयामास भार्गव। व्योमवाणी तदैवाभून्मारिषे खिद्यतामिति। उद्यमः सफलस्तेयं भविष्यति न संशयः। एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचर। तत्ते कर्माभिधास्यन्ति साधवः साधुभूषणा। सत्कर्मणि कृते तस्मिन् सनिद्रा वृद्धतानयो। गमिष्यति क्षणाद् भक्तिः सर्वतः प्रसरिष्यति। इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं। नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन्। नारदुवाच। अनयाकाशवाण्यापि गोप्यत्वेन निरूपितम्। किं वा तत्साधनं कार्यं येन कार्यं भवेत्तयोः। क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं। मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया। सोतुवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः। तीर्थं तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान्। वृत्तान्तः श्रूयते सर्वैः किञ्चिन्निश्चित्य नोच्यते। असाध्यं केचन प्रोचुर्दुर्गेयमिति चापरे। मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिताः। हाहाकारो महानासीत् त्रैलोक्ये विस्मयावह। वेद वेदान्त घोषैश्च गीता पाठैर्विबोधितं। भक्तिज्ञान विरागाणां नोदतिष्ठत्रिकं यदा। उपायो न परोऽस्तीति कर्णे कर्णे जपञ्जना। योगिना नारदेनापि स्वयं न ज्ञायते तु यत्। तत्कथं शक्यते वक्तुमितरैर्यमानुषैः। एवं ऋषिगणैः पृष्टैर्निर्णीयोक्तं दुरासदं। ततश्चिन्ता तुरसोऽथ बदरीवनमागतः। तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः। तावद्ददर्श पुरतः सनकादीन् मुनीश्वरान्। कोटिसूर्यसमाभासानुवाच मुनिसत्तमः। नारदुवाच इदानीं भूरि भाग्येन भवद्भिः सङ्गमो भवत्। कुमारा ब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि। भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः। पञ्चहायन संयुक्ता पूर्वेषामपि पूर्वजा। सदा वैकुण्ठ निलया हरिकीर्तन तत्परा। लीलामृतरसोन्मत्ता कथामात्रैकजीवनः। हरिः शरणमेवं हि नित्यमेषां मुखे वचः। अतः कालसमादिष्टा जरायुष्मान् न बाधते। येषां भ्रूभङ्गमात्रेण द्वारपालौ हरेः पुरा। भूमौ निपतितौ सद्यौ यत्कृपातः पुरं गतौ। अहो भाग्यस्य योगेन दर्शनं भवतामिह। अनुग्रहस्तु कर्तव्यो मयि दीने दयापरैः। अशरीरगिरोक्तं यत् तत्किं साधनमुच्यताम्। अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं। भक्तिज्ञान विरागाणां सुखमुत्पद्यते कथं। स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः। कुमाराऊचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह। उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि। अहो नारद धन्योऽसि विरक्तानां शिरोमणिः। सदा श्रीकृष्णदासानाम् अग्रणीर्योर्गभास्करः। त्वयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनि। घटते कृष्णदासस्य भक्ते संस्थापनः सदा। ऋषिभिर्बहवो लोके पन्थानः प्रकटीकृताः। श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदा। वैकुण्ठसाधकः पन्थाः स तु गोप्यो हि वर्तते। तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते। सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत्पुरा। तदुच्यते शृणुष्वाद्य स्थिरचित्ता प्रसन्नधि। द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे। स्वाध्यायज्ञानयज्ञाश्च ते तु कर्म विसूचकाः। सत्कर्म सूचको नूनं ज्ञानयज्ञः स्मृतो बुधैः। श्रीमद्भागवतालापः स तु गीतसुखादिभिः। भक्तिज्ञानविरागाणां तद्घोषेण बलं महत्। व्रजिष्यति द्वयो कष्टं सुखं भक्तेर्भविष्यति। प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वने। कलेर्दोषा इमे सर्वे सिंहशब्दात् वृका इव। ज्ञानवैराग्य संयुक्ता भक्ति प्रेम रसावह। प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति। नारदुवाच वेद वेदान्त घोषैश्च गीता पाठैः प्रबोधितं। भक्तिज्ञान विरागाणां नोदतिष्ठत्रिकं यदा। श्रीमद्भागवतालापात् तत्कथं बोधमेष्यति। तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे। छिन्दन्तु संशयं हेनं भवन्तो मोघदर्शना। विलम्बो नात्र कर्तव्यः शरणागतवत्सला। कुमाराऊचुः वेदोपनिषदां सारा जाता भागवती कथा। अत्युत्तमा ततो भाति पृथग्भूता फलाकृतिः। आमूलाग्रं रस तिष्ठन्नास्ते न स्वाद्यते यथा। स भूयः सम्पृथग्भूतः फले विश्वमनोहरः। यथा दुग्धे स्थितं सर्पिर्न स्वादायोपकल्पते। पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम्। इक्षूणामपि मध्यान्तं शर्कराभ्या प्रतिष्ठते पृथग्भूता च सामिष्टा तथा भागवती कथा। इदं भागवतं नाम पुराणं ब्रह्म संहितं भक्तिज्ञान विरागाणां स्थापनाय प्रकाशितं। वेदान्त वेद सुस्नाते गीताया अपि कर्तरि परितापवति व्यासे मुह्यत्य सागरे। तदा त्वया पुरा प्रोक्तं चतुश्लोक समन्वितं तदीय श्रवणात् सद्यो निर्बाधो बादरायणः। तत्र ते विस्मयः केन यतः प्रश्नकरो भवान्। श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनं। नारदुवाच यद्दर्शनं च विनिहन्त्य शुभानि सद्यः श्रेयस्तनोति भवदुःखदवार्दितानां निःशेषशेषमुखगीतकथैकपाना प्रेम प्रकाशकृतये शरणं गतोऽस्मि। भाग्योदयेन बहुजन्म समर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै। अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय हि तदोदयते विवेकः। स्वस्ति श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवत माहात्म्य कुमारनाथ संवादो नाम द्वितीयोत्सवः। श्री बालकृष्णार्पणमस्तु।